ॐ निधनपतये नमः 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 हिरण्याय नमः ऊर्ध्वलिङ्गाजनमः नमः सुवर्णाय नमः सुवर्ण लिंगाय नमः दिव्याय नमः दिव्य लिंगाय नमः भवाय नमः भव लिंगाय नमः सर्वाय नमः सर्व लिंगाय नमः शिवाय नमः शिव लिंगाय ज्वला जनमः ज्वललिङ्गा जनमः आत्मा जनमः आत्मलिङ्गा जनमः परमाजनमः परमलिङ्गा जनमः एतत् सोमस्य सूर्गस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाता य वै नमो नमः भवे भवेनाति भवे भव स्व माम् भवोद्भवाय नमः वामदेवा जनमो ज्येष्ठा जनमः जनमो रुद्रा जनमः काला जनमः कलविकर्णा जनमो बलविकर्णा जनमो बला जनमो बलप्रमथना जनमः सर्वभूतदमना जनमो मनोन्मना जनमः अघोरेभ्यो थोरेभ्यो घोरघोरतरेभ्यः सर्वे एभ्यः सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपा जहिरण्यपतयेऽम्बिकापतय उमापतजे पशुपतजे नमो नमः ऋतगुम् सत्यम् परम् ब्रह्मपुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरे तम् विरूपाक्षम् विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै नमो अस्तु पुरुषो वै रुद्रः सन् महो नमो नमः विश्वम्भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् यजत् सर्वो ह्येष रुद्रस्तस्मै नमो अस्तु कद्रुद्राज प्रचेतसे मीढ़ुष्टमागत व्यसे वोचे वशंतमगुं हृदे सर्वोह्येश रुद्रस्तस्मै रुद्राज नमो अस्तु ओम शांति शांति शांति